ओम सकलप्रहारेण देवी देव्याः जगन्धरिण्याः जगन्मङ्गल दादिन्यायाः सितानलभावाणि सप्तदक्षिणसर्पितायाः अस्मिन्ने वराह्यम्बिकायाः परिपूर्णनुग्रहेण च पञ्चम्यां देव्याः आराधनपूर्तिकालसमये देवीपादारविन्दयुगले अट्टपुष्पार्चनपूर्वकम् ॐ ह्रीं वामायै नमः वेदायै नमः रौद्रै नमः नमः कलेहन्ये नमः प्रमदन्ये नमः नमः देवी नमः देवी नमः देवी नमः देवी नमः देवी नमः निर्मिणे नमः कालिके नमः सूर्ये नमः सरस्वती नमः महालक्ष्मी नमः।